काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः।
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः
तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्तिका च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः